प्रलसत्मत्रोर्विमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृतोङ्कारशुण्डक्रियादृक् दन्त्यास्योऽयं हठाद्वः प्रदहतु प्रशमयतु दुरितं शक्तिजन्मा गणेशः। स्वामी चरणों। नारायण। आज हठाद्वः शमयतु दुरितं शक्तिजन्मा गणेशः। प्रणिमित स्वामी चरण नमो नारायण। हाँ जी, नारायण। आचार्य चरण कमलेभ्यो नमो नारायण। मम ध्वनि तत्र सम्यक् श्रूयते? जी स्वामी चरण आया ये आयाति स्वामी चरण। अच्छा, ओ भोवी जी किञ्चित् अस्मात् पठ्यताम्। जी स्वामी चरण। शिवम मणि जी संप्राप्ता निर्गता हुआ निर्गता क्रियते कश्चित् कार्यं भविष्यति। श्री गुरुभ्यो नमः। शून्यमम्ब महमुच्यसे तु या यत्त्वमत्र गगने सदोदिता अत्र दिव्यमौघमद उद्गिरन्त्यसौ स्पर्शमुच्छसिः वामविग्रह भगवत्या वामेश्वर्याः विभीषय नानाविधविद्यौघजननी त्वेन अम्बां स्तौति तत्स्वरूपं निरूपयितुमाह। शून्यं प्रकाश्य संबंधरहितं प्रकाश्यं किम् इदंगारास्पदत्वम् इदंता भवति प्रकाश्यम् अहंता भवति स्वप्रकाशात्मा शिवः तयोः संबंधराहित्यं यत् महं ज्योतिः अर्थात स्वप्रकाशात्मना या अवस्थितिः तत्र प्रलय सुषुप्ति समाधिषु प्रलयेऽपि सुषुप्तौ समाधौ अहन्तायातिरेकः भवति। इदमांशः किञ्चिदेव भवति न वा भवति चैत्यं नैव भवति। तो यत्त्वं ज्योतिरूपं तत्र ज्योतिरूपं स्वप्रकाशात्मना परमे उपरि सामरस्य रस इत्यस्य उल्लासः अस्य वार्ता आसीत्। तत्र किम् भवति भोग्य भोग विभाग विगलित भोग्य भोक्तृविभागः। एवमेव यहाँ भी ज्योतिरुच्यसे प्रलय सुषुप्ति समाधिषु तत्र ज्योतिरूपं त्वं ज्योतिरूपं ज्योति अस्माभिः यत् ध्येयते ज्योतिः ज्योतिश्चरणाविधानात् ज्योतिरधिकरणे तो ज्योतिरूपं भगवती एव वर्तते। श्रवणं जी तत्र मम ध्वनिः जी सा न प्राप्नोति। आयाति स्वामी चरण।
किञ्चित् इदानीं संस्कृते इदानीं श्रोतुं शक्यते गोदादिभिः? जी स्वामीचरण अच्छा श्रोतु तद् ज्योतिः ज्योतिरूपेण चिदात्मना अवस्थानं भगवत्या कदानीं भवति स्वसंविदाकारतया प्रलयदशायां सुषुप्तिदशायां समाधिदशायां प्रलय सुषुप्तिदशायां तत्र एकं सूत्रं वर्तते बीजावस्थापन प्रविलापनतस्थानि तथापि तद्वद पञ्चकृत्यानि करोति बीजावस्थानं भवति यदानीं प्रपञ्चः षट्त्रिंशत् तत्त्वात्मकं विश्वं प्रपञ्चरूपेण वटधान्यकणिकान्यायेन अवतिष्ठते तो तत्र किञ्चित् इदन्तायाः अर्थात् प्रमेयलेशः तदानीं वर्तते तद्भवति प्रलयदशायां सुषुप्तिदशायां समाधिदशायां भवति चिदात्मना ऐक्यं प्राप्त ऐक्यभावः तद्भवति समाधिषु इति शेष यत्त्वं ज्योतिरूपम् अत्र शरीरान्तः देशे गगने चिदगगने ज्योतिरात्मशरीर शक्तिरूपेण सदा उदिता तो तत्र कदाचित् विज्ञातार न दृशुर्दृशेर्विपरिलोपो विद्यते अविनाशित्वात् तो सतत उदिता नित्यमलुदृक्शक्तिधाम रूपेण तत्र सदैव उदिता तत्र अस्तमितं भवति यदानीं किम् अस्य प्रलयदशायां सुषुप्तिदशायाम् इदानीं चैक्यस्य अतिरेके सति भवति किम् आच्छादनं तो तत्र एवम् आच्छादनं न भवति सदैव उदिता कलिलावस्थायां देशिकवर्यस्य विश्वोन्मेषदशायां देशिकवर्यस्य यावान् उन्मेषः कलिलावस्थायामपि तावानेव भवति तस्य नाम भवति नित्यमलुप् दृक्शक्तिधामता तो नित्यमलुप् दृक्शक्तिधामता तद्भवति सदाशिवदशायां नित्यमलुप् दृक्शक्तिधाम दशायां ज्योतिरात्म शक्तिरूपेण सदैव उदिता तत्कदानीमपि तस्य आच्छादनं न भवति कदानीम् अस्तं न भजते अस्तं न गच्छति सकृद्दिवा अस्य सकृद्दिवा भवति एवं शास्त्रेषु उपनिषत्सु अपि वर्तते अतः चिद्गगनात् नानाविधं दिव्यौघम् आगमवर्णिताः आचार्यपरम्परारूपम् अम्बापरम्परारूपं च उद्गिरन्ति असौ प्रागुक्तमहरूपा त्वं स्पर्शचक्षुरिन्द्रियादीनां सम्बन्धम् उज्झसि इंद्रिय प्रत्यक्षं तत्र न भवति कर्णेन्द्रियाणां मनसि मनसः बुद्धौ बुद्धिः इत्यादि संहारक्रमेण चक्षुरादि विषयेन्द्रिय सन्निकर्ष जन्याप्रमा तत्र न भवति भगवत्या तो चक्षुरादि इंद्रियाणां संबंधम उज्जसि त्यजसि इंद्रियगोचरत्वं न प्राप्नोषि आचार्य परंपरा भवति अंतःकरण असंभिन्न रूपेण अंतःकरण संभिन्न रूपा परंपरा यदा अध्यापकैः छात्राः अध्याप्यन्ते लौकिकासु पाठशालासु तद्वत् एवं न भवति भगवत्याः चिदगगनात् आचार्य परंपरा कथम उदयति तस्य पूर्वम् एकस्तु व्योमगा व्योमेशी व्योमचारिणी व्योम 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 व्योमस्था व्योमगा व्योमचारिणी व्योमेश्वरी और पंचमी भवति चिदाभास व्योमामा एवं पंच व्योमाम्बा रूपेण प्रथमः गुरुक्रमः निर्गच्छति कुतस्मात् चिदगगनात् तदनन्तरम् आचार्य परंपरा रूपम अम्बा परंपरा रूपम च आचार्य परंपरा रूपम अम्बा परम अत्र अम्बा आचार्याः अत्र भवन्ति आदिनाथ अनादिनाथ अनामयनाथ और आदि अनादि अनामय अनंत
चिदाभासव्योमाम्बा। पंचव्योमाम्बा भवति अम्बा परंपरा और पंचाचार्याः आदिनाथादयः भवन्ति आचार्य परंपरा। उद्गरन्ति असौ प्रागुक्त असौ प्रागुक्त प्रागुक्त किमासीत् किं वर्तते प्रागुक्तं प्रागुक्तम् अहं महरूपा महप्रकाशः स्वप्रकाशात्मरूपा त्वं स्पर्शं संबंधमुज्जस्य अर्थात विषयेन्द्रिय सन्निकर्ष जन्याम प्रमाम अत्येदि। साधारणतः लौकिकाः जनाः शब्दस्पर्श रूपरसगन्धेषु एव परिमिताः। गुरुश्च लौकिके लौकिकासु पाठशालासु गुरवः शब्दात्मकं शास्त्रम् अध्यात्मं वा पाठयन्ति। शिष्येभ्यश्च शब्दात्मकत्वेन तत् श्रूयते। तो एवं शाम्भव परंपरायाम एवं न भवति। शाम्भव परंपरायाम अशब्दमस्पर्शम नित्यमगंधवच्च यतलक्षण अशब्दमस्पर्शम नित्यम अरूप नित्यमगंधवच्च यत् शब्दस्पर्श रूपरसगन्धादिभ्यः उत्तीर्ण इन्द्रियगोचरत्वं न प्राप्नोषि इति यावत् यतस्त्वं वामविग्रह लोकविपरीतस्वरूप। अत्र वाम इत्यनेन वामाचार दिक् असकृत् व्याख्यात्रिणा प्रोक्तम्। अन्यथा वाम इति पदस्य तु अर्थः वामरमणीयम्। वाम नाम वामा भवति वामनी भामनी च वामा वामनी वाम भवति अतीव लावण्ययुक्तं सुन्दर सौन्दर्यशाली भवति वामा। वाम विग्रह वाम मार्ग व्यपेक्षया वाम विग्रह लोक विपरीत स्वरूप। तत्र वाम मार्गे एवं प्रत्यते यत् बंध हेतुत्व तस्मै तेन एव मोक्षः अपि भवति। कंटकेनैव कंटकम् औषधं विषमौषधम्। तर्हि गेहं नाकति गर्वित प्रणमति स्त्री संगमः मोक्षते। मृत्युर्वैद्यति पातकी सुकृतति क्ष्मा वल्लभो दासते। तां वन्दे भवभीतिभञ्जनकरीं गौरीं गिरीशम्। गौरीं गिरीशप्य गौर्ये तत्र सौन्दर्यलहर्यां ये वर्तते त्रिपुरमहिम्नस्तोत्रे दुर्वाससा एवं प्रोक्तम्। गेहं नागति गर्वित प्रणमति क्ष्मावल्लभः दासति। तत्र वाम विग्रहे लोक विपरीत स्वरूपा। सर्वजन प्रायशः विषयेन्द्रिय सन्निकर्ष विषयेभ्यः निर्विण्णानाम् एव मोक्षः भवति इति सर्वो जनाः जानाति। किन्तु विषयेषु सकलकरणेन्द्रियैः विषयान् भुञ्जानाः कञ्चित् कालम् अवष्टम्भः परा पूजा इति अर्थपरोऽयं सन्दर्भपरोऽयं ग्रन्थः इति ब्रुवतः इति भास्कररायः। लोकविपरीत स्वरूप। तो तत्र उपरिष्टात् स्थूलेक्षिकया लोकविपरीतं मन्यते। तत्र पातकी सुकृतति अर्थात येन अधीक्षितानां यत् पातकाय भवति यत् येन अधीक्षिताः जनाः येन नारकिनः भवन्ति तमैव आचरन् कौलिकः परमं पदं प्राप्नोति। स्वप्रकाशात्मना तादात्म्यं प्राप्नोति। इन्द्रियगोचरत्वं च लोके हि यत् सरितसमुद्रादिमौघम् उद्गिरति तदेन्द्रिय संबंधम नोजयति। विपरी लोक विपरीत स्वरूप अस्यार्थांतरो एवि कश्चित् धीरः प्रत्यगात्मानमैक्ष। भगवती एव स्वयं देखो तत्र लिखितं त्रिपुरात्रापिनि प्रतिपदनात्यभिकान् यह ये अविद्या काम कर्मणा भगवती एव बहिर्मुखतया जनान् शब्दस्पर्श रूप रस गंधानां प्रति प्रेरयति। तत् अधीतम् अस्माभिः पुरा खेचरी स्पर्शाय भवति गोचरी भवति गंधा आररी रहस्यरमण उत्सुका। तो तत् इंद्रियेषु इंद्रियाणां बहिर्मुखतया या प्रवृत्ति हेतु प्रवृत्ति निमित्त हेतु सा भगवती एव वर्तते। किंतु यम
पाशात् मोचयति यम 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 उद्धर्तु कामः तान् अभीकान् निष्कामान् तेषां हृदयात् कामना सर्वादौ कामनाः निरस्यन्ते तदनन्तरं सा आत्मोन्मुख्यतया तान् प्रवर्तते मोहिता मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज किं वर्तते जी बॉबी भट्टे शरणं परमेश्वरी शरणं परमेश्वरी तो इदानीं भगवत्या एव बन्धहेतुत्वं सै भोगस्वर्गापवर्गता आराधिता सैव नृणां भोगस्वर्गापवर्गता तो सा एव आराधिता भोगाय भवति स्वर्गाय भवति अपवर्गाय च भवति मोक्षाय अपि भवति तो एवं वामः लोकविपरीतस्वरूपा बहिर्मुखतया इन्द्रियाणां विषयाणां प्रति या गतिर्भवति पराञ्जिखानि वेदन स्वयंभू इति भवति लौकिकपद्धति यतो हिरण्यगर्भेण ब्रह्मणा सर्वेपि एवमेव निर्मिताः कश्चिद्धीरा प्रत्यगात्मानमैक्षत तत्र शक्तिपातादिभिः विषेन्द्रियसन्निकर्षेद जन्य विषयेभ्यः स्वात्मानम् आकृष्य प्रत्याहृत्य इन्द्रियाणि मनसि मनः बुद्धौ बुद्धिं महत्तत्वे महत्तत्वम् अव्यक्ते अव्यक्ताद् परतरे भगवत्यां नियोजयति तत् स्वयं स्वपौरुषयत्नेन कोऽपि एवं विधातुं न शक्नोति लोकीः यत् सरितसमुद्रादि एकम् ओघमुद्गिरति तदिन्द्रियसम्बन्धं नोच्छति तो यथा सरितसमुद्रादि औघम् अर्थात् समुद्रं प्रति गच्छत्यः ये सरित तटाक इत्यादि यत् जलं भवति सरित नद महानद इत्यादि रूपेण ते आपाततः समुद्रं प्रति गच्छन्ति बहिर्मुखतया तद्भवति लौकिकी पद्धति किन्तु त्वं दिव्यौघमुद्गिरन्त्यपि दिव्यौघ आचार्य रूपेण दिव्यौघ सिद्धौघ मानवौघ रूपेण शिष्यम् अनुजिघृक्षति और एतेषां स्पर्शमुज्झसि इति वामविग्रह त्वम् इति विशेषः लौकिकपद्धत्या सर्वो जनाः मोहितः किं भवति तस्मिन् आख्याने वर्तते पीड्यमानानभिक्षुधा किं वर्तते भवता स्मर्यते दिवाकर जी न सन्ति पश्येतान् पश्येतान् अस्मै हुई प्रणम्यते स्वर्ण नारायण जी पीड्यमानानभिक्षुधा ये तत्र दृष्टान्तः दीयते अस्य मेधाऋषिणा मायया भगवत्याः व्यामोहिता ते स्वयं क्षुधया पीड्यमानाः अपि स्वशावकान् रपि शोभयामास तो एवं सर्वो जनः निसर्गतः अपि भगवत्या प्रेरिता अविद्या काम कर्म चक्रे दन्द्रम्यमानः विद्यते ये तु एकान्ततः मोक्षाभिलाषः ये भगवत्या उपकृताः तेषां कृते भगवती आचार्य दिव्यौघ सिद्धौघ मानवौघ रूपं धृत्वा तान् शक्तिपात पाशच्छेदनादिभिः तान् अर्थात पुत्रक दीक्षा विधौ तान् मोचयति त्वं तु त्वम् इति विशेषः त्वं तु दिव्यौघम् उद्गिरन्त्यपि स्पर्शमुच्छसीति तो स्पर्शपर्यन्तं तत्र आकाशे भवति स्थूलाकाशः चिदाकाशः चित्ताकाशः और किं भवति परमाकाशः चिदाकाशः चित्ताकाशः चिदाकाशः परमाकाशः परमाकाशे भगवती व्योमेशी व्योमगाम्बा व्योमचारिणी इत्यादि रूपेण तो वर्तमाना और दया एव तेभ्यः एव रूपेभ्यः साधकान् तत्तत् पाशेभ्यः विषयेन्द्रिय सन्निकर्षजन्येभ्यः प्रतीतिभ्यः तान् परावृत्य
स्वयं स्वात्मनि अवस्थापयति। कालकर्षिणी इत्यस्य निरूपणावसरे किं प्रोक्तं, स्वस्मिन् कालातीते स्वस्वरूपं प्रापयति। कालात् मरणधर्मान् ततः आकृष्य, अर्थात समनी दशातः आकृष्य उन्मन्याम, यत्र कालातीते उन्मन्याम स्वस्वरूपे अवस्थापयति, सन्निकटं स्थापयति, यद्वा स्वात्मभावं प्रापयति। तो एवं भवति भगवत्याः वामविग्रहात्वम् इति विशेषः। अत्र वाम लोकरूढ्या बहिर्मुख प्रसरं व्याहन्य, तत्र प्रसरं प्रसरात् भक्तं व्यावृत्य स्वभावं प्रापयति इत्येवस्य वामविग्रहः। तो तद्लोकविपरीतं भवति। कश्चित् धीरः प्रत्यगात्मानमर्च, स कश्चित् धीरः का खलु मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामवसिद्धानां कश्चित् मां वेति तत्त्वतः। सहस्रेषु मनुष्येषु सिद्ध्यर्थं कश्चित् यतमानः भवति, तादृशेषु यतमानेषु सहस्रेषु कश्चित् विरलः भवति आत्मानं तत्त्वतः स्वात्मानं जानाति। तो एवं ये तत् स्वयं स्वपौरुषेण यत्नेन न भवति, गुरुणा अनुग्रहीता, भगवत्याः अनुग्रहीतः एव एवं भवति। अतएव वामविग्रहः त्वम् इति विशेषः। स्पष्टं भवति भोवी? यदा शक्तिः चिद्गगनस्य परं पारम् आगच्छति, तो एका शक्तिः चिद्गगने निवसति। चिद्गगन चंद्रिका ग्रंथस्य विधानम् एव चिद्गगन चंद्रिका वर्तते। चिद्गगने चंद्रिकावत् महत् आह्लादाय आनंदरूपेण अवतिष्ठति, अन्याश्च अवस्थापयति भक्तान् शिष्यान् योगीन्। तो तदा यदानीं शक्तिः चिद्गगनस्य परं पारम् आगच्छति, तदा तस्याः कार्याभावेन चिद्रूपे शिवे निलीनायाः चित्तरूपत्वम् एव। चितिरेव संकोच, चितिरेव चैतन्यपदादधिरूढा चिति संकोचात्मा चित्तम। तो सा एव चित्तरूपेण तो कार्याभावेन चित्तरूपे शिवे निलीनाय, तत्र चित्तरूपे शिवे इति शिवः चित्तरूपः, तत्र चित्तं मंत्र इत्यादि विधौ चित्त एव शिव एव चित्तरूपेण वर्तमान। कथं वर्तमान? तिरोधान, तत्र भवति स्वयं स्वात्मनः पारमैश्वर्यम् आच्छाद्य चित्तादिरूपेण संकल्प विकल्पादिभिः आवृतः। यथा ये कश्चित् CID जनाः वेषं धृत्वा नानाविधं शैलूषादिवत् तिष्ठति, एवमेव शिवः अपि आत्मनः शिवत्वं गोपायित्वा चित्ततादात्म्यापन्नः सन् संकल्पविकल्पादिभ्यः स्वात्मानं गोपायति, आच्छादयति। अस्य नाम भवति तिरोधानम्। तिरोधानशक्तिम् आसाद्य चित्तरूपे शिवे निलीनायाः चित्तरूपत्वम् एव भगवद्या एव भवति। न तु पृथक् सत्ता प्रतीतिर्वा अस्ति तस्य चित्तस्य। यदा तु स्पन्दनरूपम् आद्यविकारं प्राप्ता, आद्यविकारं स्पदी, यत् आदौ इच्छाया प्रथमा त्रुटिः सृक्षोन्मेषः भवति निस्तरंगे। यथा निस्तरंग समुद्रवत् शिवः स्वमहिम्नि अवस्थितः भवति, तदानीं यत् सृक्षोन्मेषः भवति तद्भवति गर्हिता गर्हितत्वं, कुत्सिता कुत्सितत्वं। तत्र भवति इच्छाशक्तेः स्वातन्त्र्यशक्तेः संयोगात् किंचित आद्यविकारः नाम सशिक्षोन्मेषः, यद्वा पंचकृत्य कार्यत्वं, पंचकृत्ये प्रवृत्तिः, पंचकृत्येषु प्रवृत्तिः। तो पंचकृत्य आद्यविकारं प्राप्तया शक्त्या सह शिवस्य संश्लेषः। तो आद्यविकारः अत्र सशिक्षोन्मे एकोऽहं बहुश्यामः, स एकाकी नारमत द्वितीयमैच्छत
बहुस्यां प्रजा ये या इत्यादि रूपेण भवति इच्छायाः। लौकिकानां प्रसंगे तु विकारः यदानीं मनसि क्षोभः जायते उभयोः यदानीं किं नाम संश्लेषः भवति तदानीं भवति सुशिक्षोन्मेषः। तदानीं भवति सृष्टिः। अत्र परमार्थे तु आद्यस्पन्दरूपं विकारं प्राप्तया शक्त्या सह शिवस्य संश्लेष अविनाभाव अर्थात् भोक्तृभोक्यविभागः तत्र प्रविलीयते। संश्लेष तदा तु तथा भूतया तया आलिङ्गितः शिवः चिद्गगने विराजते। विशुद्धौते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानभ्यसनिनि ययोकान्त्या यान्त्या शशकिरणसारूप्यसरणि विधूतान्तरदुहान्ता विलसति चकोरीव जगत्। शिवेन अर्थात चिदगगने विशुद्धिचक्रे यदानीं शिवः शिवया संपृक्तः सन् और कलात्मका भगवती और षोडशकलात्मकः शिवः अपि चिद्गगने यदानीं किं भवति प्रकाशमानः तदानीं सर्वापि जगति विलसति चकोरीव जगत्। तथा चकोरी चकोरी चंद्रम प्रति किम् अनवरतम अवलोकयति। एवमेव शुद्धिचक्रे भगवत्याः शिवेन संश्लिष्टा भगवती चिदगगनचंद्रके शिवः चिदगगने विराजे। चिदगगने भवति चिदंबरः और तस्य चिदंबर रूपे गगने परमाकाशे चिदाकाशे भगवती चिच्चंद्रिका रूपेण चंद्रमसः षोडशकला रूपेण विराजते। इतीमं निगूढमागमार्थं मातृस्तुति मुखेन विवृणोति। अच्छा, अत्र एकः योगशास्त्रे विशुद्धिचक्रे एवं विधः अस्य ध्यानस्य फलं भवति गूढ़ आगमरहस्यम् अधिगतिः। निगूढ़ आगमरहस्यानाम् अधिगतिर्भवति विशुद्धिचक्रे संयमेन। विशुद्धिचक्रे यदि भगवत्या एवं विधं रूपं कश्चित् साधकः योगी वा ध्यायेत् तस्मै संपूर्णम् आगमरहस्यं करतलगत आमलकवत् प्रत्यक्षं भवति। तो निगूढ़म् आगमार्थं मातृस्तुति मुखेन विवृणोति। अंबरस्य परमागता शिवे अंबरस्य परमागता शिवे सैव चित्तमनघा स्वभावतः सैव चित्तमनघा स्वभावतः स्पन्दमेद्य परमं विराजते। स्पन्दमेत्य परमं विराजते। खेचरी प्रणत खेचरस्त्वया खेचरी प्रणत खेचरस्त्वया। हे खेचरी भगवती अत्र चिदाकाशे खे नाम चिदाकाशे चरति चर्तुं शीलमस्याः इति खेचरी। तो सा खे भगवती परमागता सती स्वभावतो अनवद्या विशुद्धा नामतः अपि विशुद्धचक्रं विशुद्धौते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानप्यसनिनि। तो स्वभावतो अनवद्याः विषय संबंध जनित तत्र अहमर्थ रूपे शिवे इदंता कलंक एव भवति सावध्यत्व। तो विशुद्ध चिन्ह मात्र रूपेण स्वसंविदाकारतया अवस्थितिः चैत्यवर्ज्य चितिरूपेण अवस्थितिर्भवति अनवद्यत्वम्। विषय संबंध जनित परिच्छेदानित्यत्वादि दोषशून्य चित्तं चैतन्यं भवति। विपरीतेन यथा चितिरेव चैतन्यपदात् चैतन्यपदात् अवरूढ़ा चितिसंकोचात्मा चित्तं। तो चित्तम एव यदानीं विषय संबंध जनित परिच्छेद अनित्यत्वादि दोष शून्या भवति तत् चित्तं चैतन्यं भवति चैतन्याकारतां प्राप्नोति। अंबरस्य परमागता शिवे परमांबरस्य
परमाम्बरम हे शिवे यदानीं परमाम्बरम चिदंबरम भवति प्राप्नोति सा एव चित्तमनघा स्वभावतः अनघा सा एव चित्तं स्पन्दमेत्य परमं विराजते। प्रणतखेचरस्त्वया खेचराः देवताः एभ्यः प्रणम्यते। यमसौ प्रणतखेचरः यमादिभ्यः देवताः अपि खेचराः देवताः अपि खेचरी भावं प्राप्तायां भवतीम् और भवदाकारतां प्राप्तं शिवं च प्रणमन्ति। शिवः तत्रैव गगने त्वया सह तव आद्यविकारं परमं स्पन्दमेत्य विराजति। अत्र परमं स्पन्द्यम् आद्यस्पन्द स्वेच्छाया प्रथमा त्रुटिः। तो शिव एव अकारादि शिव एव षोडशकलारूपेण तत्र विराजते और सप्तदश्यां कलायां सम्पूर्णं विश्वप्रपञ्च प्रविलीयते और तत्र विश्वप्रपञ्चम् एव सावत्यत्वं विश्वप्रपञ्चश्लेष एव सावत्यत्वं। तो तत्र गगने चिदंबरे त्वया सह तव आद्यविकारं परमं स्पन्दमेत्य विराजते। तव आद्यविकारः सशिक्षोन्मेषः स्वातन्त्र्यशक्तिशबलितः सन् शिवः ज्ञानेच्छाक्रियारूपेण पञ्चकृत्यकारित्वं। तत्र पञ्चकृत्यकारित्वं परमेश्वरस्य केवलं तद्भवति क्रीडामात्रम्। परमेश्वर्याः वा क्रीडामात्रम्। चिति स्वतंत्रा विश्वसिद्धि हेतु स्वतंत्रा नाम तत्र केनापि अप्रेरिता न नियोजिता तद्भवति स्वातंत्र्येण विश्वसिद्धि हेतु विश्वस्य विश्वसिद्धि अर्थात सृष्टिशिल ग्रह इत्यादीनाम इत्यादि हेतु होता। शिवष्टतया संश्लिष्टः अनुरूपः पंचकृत्य कर्ता परमेश्वरः भवति। तो एवं परमं स्पन्दं वेद्य भगवती विराजते व चित्कलायां चित्कला भवति चित्गगने चित्कला चंद्रमसः ये प्रसिद्धम् एव कामकलात्मकत्वं काम किं षोडशकलात्मकः कामपुरुषार्थपरत्वं चित्कलायाः भवति चंद्रमसः। अतएव आद्यस्पन्द आद्यविकारम् आद्यविकारः आद्यस्पन्द इत्यादि उल्लेखः वर्तते। एतेन प्रत्यभिज्ञानतयोक्त चितिशक्तेः आरोहावरोहयोः क्रमो दर्शितः। प्रत्यभिज्ञानतये चितिशक्तेः आरोहक्रमे किं भवति मेयेन्धनं पृष्यति। आरोहक्रमे मेय इंधनं पृष्यति। मेय इंधनम् अर्थात पृष्यति दहति। मेयेन्धनं दग्ध्वा केवलं विशुद्ध प्रमात्र परप्रमात्र रूपेण अवतिष्ठते। और अवरोह क्रमेण भवति चैतन्यादि रूपेण तद्भवति। इदन्तायाः अतिरेकः भवति। चैत्य अतिरिक्त दशा बहिर्मुखतया भवति। ये भवति शुद्ध विद्या दशायां किंचित अतिरिक्त चैत्य दशायां भवति अवरोह। आरोह अत्र विपरीतम् उच्यते। आरोह किं ये सूत्रं किं वर्तते मेयेन्धनं पृष्यति। तो क्रमो दर्शितः पूर्वमिन्द्रियवृत्तिषु खेचर्यादिस्वरूपम् उपदर्शितं साम्प्रतं सृष्टिसंहारेषु प्रकारान्तरेण इन्द्रियवृत्तिषु वर्णक्रमेण परस्यां वाचि च खेचर्यादिस्वरूपं 12,000 अत्र 12,000 श्लोकषट्कैः षटकेन अग्रिमेण षटकेन एव खेचर्यादिस्वरूपत्वं वाचिखेचर्यादिस्वरूपत्वं वर्णयितुम् उपक्रम्यते। और तत्र पूर्वं क्रमलक्षणानां स्पन्दसृष्टौ खेचरी स्वरूपं मुक्त्वा क्रमसृष्टौ भूचरी स्वरूपं दर्शयति। तो क्रम इत्यनेन तु भवति सृष्टि संहार तिरोधानं क्रह एव क्रमः। अनाख्यभाषा इति वा क्रमः। अग्रे सृष्टि स्थिति संहार अनाख्यभाषा इति वा क्रमः। और अक्रमः भवति सृष्टि संहार अनाख्यभाषा इत्यनयोः
अनाख्य इत्यस्य अत्र भवति अक्रमः। तो आदौ स्पन्दसृष्टौ खेचरीस्वरूपं मुक्त्वा अक्रमसृष्टौ, अक्रमसृष्टिः अनाख्य पदे भाषापदे वा, भाषापदम् अत्र न उल्लिखितं, केवलम् अनाख्यपदम् उपरि एकवारं लिखितं। तो अनाख्यपदे अक्रमसृष्टौ भूचरीस्वरूपं दर्शति। पुरा भूचरीस्वरूपं दृष्टं। स्पर्शा भूचरी बहु स्पर्शहानि किं भूचरी किम् आसीत्? स्पर्शहारिणी तत्र आसीत् क्रमसृष्टौ। इदानीम् अक्रमसृष्टौ व्यक्तक्रमविजृम्भिता शिवे त्वं विशिष्टभुवनद्वयोदया सैव सञ्चरसि व्यक्तक्रमविजृम्भिता शिवे। व्यक्तक्रमं विजृम्भिता शिवे व्यक्तमक्रमविजृम्भिता शिवे व्यक्तमक्रमविजृम्भिता शिवे त्वं विशिष्टभुवनद्वयोदया तं विसृष्टभुवनद्वयोदया सैव सञ्चरसि संश्रिता यदा शैव सञ्चरसि संसृता यदा भूचरी भवसि संज्ञया तदा। भूचरी भवसि संज्ञया तदा। पुरा भूचर्याः भूचरी इति रूपेण किं वामेशी गोचरी भूचरी वामेश्वरी खेचरी गोचरी खेचरी दिक्चरी और भूचरी। तत्र भूचरी इत्यत्र गोचरी ग्रहणस्य सम्मुख भूचरी भवति गन्धहारिणी, गोचरी स्पर्शसङ्ग्रहे स्पर्शसङ्ग्रहणं तत्र आसीत् क्रमसृष्टिः। क्रमसृष्टि दृष्ट्या भूचरी इदानीम् अक्रमसृष्टिदृष्ट्या भूचरी स्वरूपं वर्ण्यते। व्यक्तम् अक्रमविजृम्भिता शिवे त्वं विशिष्टभुवनद्वयोदया। भुवनद्वयोः अर्थात् द्वयोः भुवनयोः, अत्र भुवनद्वय इति भूमिस्वर्गलक्षणस्य उदयः इति लिखितं। भुवनद्वयोदया यद्वा भुवनः विशिष्टभुवनद्वयोदय। भुवनद्वयः एकस्तु भुवनं भवति अष्टोत्तरशतभुवनात्मकं, कालाग्नि रुद्रम् आरभ्य शिवपर्यन्तानि अष्टोत्तरशतभुवनानि भवन्ति। अपरः भवति एतेषां ये भुवनं भवति प्रकाशाद्वा, अस्य विमर्शाद्वा किं भवति? त्वं विशिष्ट केतु हि तत्र भुवनकर्तृतामात्मनः विशिष्टभुवनद्वयोदय। भुवन तत्र भूरादीनां तु लोक इत्येव प्रथा वर्तते। विशिष्टभुवनद्वयोदय, भुवन और तत्व मंत्र, तत्व कला मंत्र, मंत्राध्व भुवनाध्व। भुवनाध्व मंत्राध्व इति उभयोः तत्र जातौ एकवचनम् इति रीत्या भुवनद्वयोदया त्वं सैव सञ्चरसि संश्रिता यदा भूचरी भवसि संज्ञया तदा। सा एव यदानीं संश्रिता भुवनं संश्रित्य यदानीं संचरसि विहरसि व्याप्नोति तदा तवाविधानं भूचरी इति संज्ञा भवति। भू इति अनेन भूचरी इति भुवन इत्यनेन अपि अस्य व्युत्पत्तिः शक्यते। देशिवे प्रागुक्ता खेचरी एव त्वं व्यक्तं स्फुटं यथा भवति तथा व्यक्तम् इति क्रियाविशेषणम्। अक्रम विजृम्भिता, अक्रमेण युगपद विजृम्भिता, विस्तारमापन्ना, अत एव विशिष्टभुवनद्वयोदया। विविधरूपेण सृष्टो भुवनद्वयस्य भूमिस्वर्गलक्षणस्य उदयो यया सा तथा भूता। अत्र भुवनद्वयम् ऊर्ध्वाधरलोकत्वेन, तत्र विभागमाश्रित्य ऊर्ध्वाधः इति ऊर्ध्वा अधरलोकत्वेन भूलोकम् आरभ्य तल अतल वितल तलातल सादल इत्यादि सप्तपातालाः और सप्तभुवनानि भूरादयः ऊर्ध्वलोका एवम् आहत्य मतान्तरे 14 भुवनानि अपि सन्ति। तो भुवनद्वयं द्विप्रकारभुवनम् ऊर्ध्वाधरलोकत्वेन विभागमाश्रिताः। और यथा टीकाकर्तुः मध्ये
भूलोक और अंतरिक्ष न वह स्वर्गलोक। तो एवं भूमि स्वर्ग लक्षण से उदयो यया तथा भूता तो यतो हि अक्रमः तो तत्र सृष्टि स्थिति संहार इति क्रमः नास्ति तत्र एवं भूता सति यदा विशिष्टं भुवनद्वयं संशिता संचरसि तो तत् विशिष्टं भुवनद्वयं विशिष्टम् अर्थात् सृष्ट्वा तस्य अभ्यन्तरे संचरसि व्याप्नोति तदानीं तया संज्ञया भूचरी भवसि। अग्रमसृष्टिश्च उपनिषदादिषु तत्र तत्र दर्शिता। तद् यथा यथाग्नेः क्षुद्रा विस्फुलिङ्गा विच्चरन्ति एवमेव अस्मादात्मनः सर्वे प्राणा सर्वे लोका सर्वे देवा सर्वाणि भूतानि विच्चरन्ति इत्यादि। अथ संहारकर्तृत्वेन दिक्चरी भूचरी सृष्टिकर्तृत्वेन भूचरी और संहारकर्तृत्वेन तत्र अक्रमपदम् अग्रे यत् प्रोक्तम् अनेन षड्भिः श्लोकैः अक्रमसृष्टिः अक्रमसृष्टिदृष्ट्या भूचरी दिक्चरी इत्यादीनां रहस्यं प्रतिपादयति। अर्थात भूचरी दिक्चरी इत्यादि रूपेण वर्तमानां भगवतीं स्तौति। संहारकर्तृत्वेन दिक्चरी सृष्टिकर्तृत्वेन भूचरी स्वं बभुस्फुरणशक्तिलक्षणम् स्वं बभुः स्वर्णशक्तिलक्षणम् तत्तदर्थमयमम्बिके क्षणात् तत्तदर्थमयम्बिके क्षणात् सैव चेत निजपदान्तवर्तिनी सैव चेन्निजपदान्तवर्तिनी संहरस्य तदापि दिक्चरी संहरस्य तदासि दिक्चरी स्फुरणशक्तिलक्षणं स्वं बभुः शरीरं तत्तदर्थमयम् हेयम्बिके तत्क्षणात् क्षणात् एकस्मिन्नेव क्षणे तत्क्षणात् तदानीमेव सैव चेत निजपदान्तवर्ति स्वं शरीरं स्फुरणशक्तिलक्षणम् एकस्तु एकेन शरीरेण स्फुरत्तात्मकत्वम् आत्मनः भवति हन्ता अनन्तस्फुरत्ता जयति जगति सा शाङ्करी स्पन्दशक्ति सा स्पन्दशक्तिरेव स्फुरणशक्तिलक्षणम् तत्तदर्थमयम् अंबिके क्षणात् तदानीमेव तस्मिन्नेव क्षणे सा एव निजपदान्तरवर्तिनी या अनन्तस्फुरत्ता ये मंत्रवीर्या हन्तानन्तस्फुरत्ता अनन्तस्फुरत्ता अर्धरूपेण एकस्तु स्फुरणशक्तिलक्षणं स्वकीयं शरीरं तदनन्तरं अर्थमयं तस्मिन् निजपदान्तवर्तिनी सा एव तम् एव स्वस्फुरणां व्याप्नोति सा एव निजपदान्तवर्तिनी संहरस्यथ यो संहारे संपूर्णं व्याप्य एव संहारः भवति कस्मिंश्चित् स्फुरत्तात्मके स्पन्दात् स्फुरत्ता रूपिणी स्पन्दे स्पन्दं यदि कार्त्स्न्येन न व्याप्नुयात् चेत् तो तर्हि संहर्तुं न शक्यते कस्मिंश्चित् एकदेशे स्थिताः अन्यस्य देशान्तरस्य संहारे समर्था न भवति अतएव संहाराय संपूर्णं व्याप्तर्येव कालाग्निरुद्रः षडध्वात्मकं प्रपञ्चं भुवनं कला और तत्वात्मकं प्रपञ्चं व्याप्नोति कालाग्निरुद्रः सर्वव्यापकः वर्तते तर्ह्येव सर्वव्यापकः तर्ह्येव सा विश्वं भस्मसात् कर्तुं समर्थः एवमेव भगवती अपि स्वस्फुरणशक्तिलक्षणं शरीरं तत्तदर्थमयमम्बिके तत्तदर्थमय एकस्मिन् एव इदानीं स्फुरत्तात्मकं विश्वप्रपञ्चरूपेण स्पन्दमाना भगवती समकालिकम् एव स्फुरणा समकालिकम् एव निजपदान्तर्वर्तिनी भूत्वा दिक्चरी रूपेण तं प्रपञ्चं
संहार से। ये संहार कर्त्या दीक्षर्या यत् अधिष्ठितम तद अतएव सा संहारकारिणी। एतत् सर्वं संहारक्रम तत्र अक्रमपदेन भवति। अक्रमपदेन तत्र स्वातन्त्र्येणापि एतेषां पौर्वापर्यक्रमः अत्र नास्ति। तो सैव निजपदान्तवर्तिनी सा एव भगवती संहरसि अथ तदासि दीक्षरी। यतो हि संहार हेतुभूता दीक्षरी भवति स्वयं स्फुरत्ता रूपेण यद् विद्यमानं तं व्याप्य तम् अधिष्ठाय तिष्ठति। अतएव तस्य संहारे अपि भवति समर्था। हे अम्बिके स्फुरणशक्तिलक्षणं चित्शक्तिरूपम्। स्फुरण चित्शक्तिरेव स्फुरति। स्फुरत्तावादे यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते। किं वर्तते? यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते। स्वं वपुः सैव प्रागुक्ता भूचरी एव चेद्यदि निजपदान्तरवर्तिनी निजं पदं निजगगनं। तो तत्र स्फुरणशक्तिलक्षणं चित्शक्तिरूपं तत्तदमयं प्रजुरं तत्तदनुस्वरूपं वा अर्थानां स्फुरणा अनतिरेकात्। स्वं वपुः सैव प्रागुक्ता। स्वं वपुः तत्र वस्तुतस्तु भगवती एव भूचरी खेचरी दिक्चरी खेचरी गोचरी इत्यादि रूपेण एका एव भगवती स्वात्मानं बिभर्ति, रूपान् बिभर्ति। किंतु प्रागुक्त इति स्वं वपुः स्फुरणशक्तिलक्षणम् अर्थात भूचरी रूपेण या स्फुरणा यत् स्फुरणशक्तिरूपम् आसादयति सा एव भगवती इदानीं दिक्चरी रूपेण तस्या संहारं करोति। तो तस्य संहारः कथं भवति? निजपदान्तवर्तिनी यावत् सृष्टिं न व्याप्नोति अर्थमय रूपेण सृष्टिं तत्क्षणात् न व्याप्नोति। झटिति सौरालोकादिवत् तत्र व्याप्तिवादे वर्तते। संकोच विकासः संपूर्णं सृष्टि घटस्थानीयां सृष्टिः यथा सौरालोकः व्याप्नोति सूर्यस्य रश्मिभिः व्याप्यते एवमेव भूचर्या यत्किमपि सृज्यते तत्सर्वं दिक्चरी रूपेण तया एव भगवत्या संह्रियते। तदा जातौ स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यत् साक्षात्करणात् साक्षात्करणात् भवेन्न पुनरावृत्तिर्भवदौ अस्मै श्रीरूपा वर्तते। शब्दराश्यन्तपूर्णा हन्तानन्तस्फुरत्ता जयति जगति सा शांकरी स्पंद शक्ति। तो या शांकरी स्पंद शक्ति ही भूचरी रूपेण सृष्टि हेतुभूता सा एव शांकरी स्पंद शक्ति ही दिक्चरी रूपेण तत्क्षणात् सृष्टिं व्याप्य निज पदांतरवर्तिनी मुकुर नगरवत् मुकुर यदा मुकुरे दर्पणे नगरः प्रतीयते एवं संपूर्णं सृष्टि प्रपंचम सात्मसात् कृत्वा तमधिष्ठाय तस्य संहार हेतुभूता भवति एवं सा भवति दिक्चरी भवति। दिक्चरी पदेन व्यवह्रिय सा इति योजना ये युष्मत् संबुध्यन्तं वर्तते सर्वत्र। संप्रति संहार क्रम संहार हेतुं गोचरी पदा विधेयाम् अम्बां वर्तते। तत् अत्र यतो हि अक्रमेण तो आदौ सृष्टेरनन्तरं स्थितिर्भवति तदत्र न स्वीकृतं क्रमः न स्वीकृतं सृष्टेरनन्तरं संहारः संहारानन्तरं पुनः किं भवति स्थितिः। क्रमं ग्रससि प्रत्यर्पितमुखी भिदाक्षया प्रत्यगर्पितमुखी भिदाक्षया भेदाक्षयात् ऐकरस्य मधिरोपितं त्रिधा ऐकरस्य मधिरोपितं त्रिधा स्वं क्रमं ग्रससि सैव चेदसौ स्वं क्रमं ग्रससि सैव चेदसौ गोचरी खलु महाम्बरान्तका। गोचरी खलु महाम्बरान्तका।
अत्र तर्ह्येव क्रमत्वं यतो हि क्रममेव ग्रससि गोचरी रूपेण भगवती किं करोति क्रमं ग्रसति स्वं क्रमं ग्रससि सैव चेतसौ गोचरी ये सा एव महाम्बरान्तगा भगवती महाम्बरान्तगा महाम्बरः चिदाम्बरः चिदाकाशे चिदाकाशे चिदाकाश अंतर्गता सा एव गोचरी इति रूपेण स्वं क्रमं ग्रससि कथं ग्रससि प्रत्यर्पितमुखी प्रत्यगर्भितमुखी भेदाक्षया प्रत्यर्पितमुखी अर्थात प्रतीपम प्रत्यक नाम प्रत्यक भवति प्रतीपम अंचति इति प्रत्यक आभिमुख्येन आभिमुख्येन प्रत्यगर्भितमुखी भेदाक्षया भेदाक्षया इति भेदस्य क्षयात् भेदाक्षयात् भेदस्य क्षयात् यद भेदः परामुखतया भेदस्य प्रसरः भवति मायीय दशायां भिन्नवेद्य प्रथात्व दशा भवति मायीयं तु अस्य विपरीतं प्रत्यगर्भितमुखा तद्भवति क्व शुद्धविद्यायाम् उद्यमो अंतःपरिस्पन्द दशायां प्रत्यगर्भितमुखतया यदा यत्र भेदः क्षीयते भेदः ऐकरस्य मधिरोपितं त्रिधा त्रिधा त्रिप्रकारम् ऐकरस्य स्वगत विजातीय स्वगत स्वगत विगत स्वगत विजातीय सजा विजातीय स्वगत सजातीय विजातीय त्रिप्रकारम यंत भेदः यत्र विगलितम और ऐकरस्य अखंड ऐकरसतया यत्र स्थितिर्भवति तत्र स्वं क्रमं संहारक्रमो स्वंक्रमम् अर्थात संहारक्रमः अस्य पूर्वं संहारक्रमः वर्तते संहारक्रमसंहार हेतुत्वम् अत्र संहारक्रमसंहार हेतुत्वं संहारस्य संहारः किम् अत्र एवं भवति ऊहा पुरा अस्मिन्नेव ग्रन्थे पुरा अस्ति सृष्टि स्थितिः सृष्टि संहारः तदनन्तरं भवति स्थितिः सृष्टिः स्थितिस्थितिः स्थितिसंहारः तदनन्तरं भवति संहार सृष्टिः संहार स्थितिः संहार संयुतिः तो संहार संहार क्रमे भगवती किं करोति स्वं क्रमं ग्रससि स्वसंहार क्रमं ग्रससि सैव चेतसौ तदानीं महाम्बरान्तर्गता चिदाकाशे अवस्थिता भगवती किं करोति गोचरी दशां मापन्ना स्वक्रमम् एव दर्शयति संहार क्रमं ग्रससि संहार श्रवणु जी स्वामी चरण तदा असौ महाम्बरगता चिदगगनादपि ऊर्ध्वं महाम्बरः चिदगगनात् ऊर्ध्वं चिदगगनं तत्र किं भवति चिदगगनम् इति उक्ते सति जडत्वविपेक्षया चैतन्यं भवति जड़ प्रपंच भूताकाश चित्ता भूताकाश स्थूलाकाश सूक्ष्माकाश विपेक्षया चैतन्याकाशः भवति चिदाकाशः भवति किन्तु अस्यापि परे चिदाकाशात् परे भवति परमाकाशः तत्परमाकाश सैव परमाकाशः अत्र महाम्बर इति पदेन निर्दिश्यते महाम्बरान्तर्गता सती गोचरी भवसि खलु इति आगम प्रसिद्धौ दिग्चरी संहार हेतु गोचरी संहार क्रम हेतु विशेषः भूचरी किमासीत् जी स्वामी चरण भूचरी किमासीत् संहार कर्म संहार ओ भूचरी भूचरी सृष्टि सृष्टिक्रम हेतु तो एवं प्रकारान्तरेण खेचरी रूपतया अम्बां स्तौति पंचधा पंचसु स्फुरति देवी वृत्तिषु तन्मयेषु यदि काचन स्वतः शश्वदाशु निखिलास्तदैवताः सामरस्य मदिरूह्य भान्त्यमोहो इदानीं पंचधा स्फुरणम् अर्थात ये पंचम वृत्तिषु पंचधा स्फुरणं तत्र तन्मयेषु यदरूपासु तद्विकारभूतासु पंचवृत्तिषु चक्षुरादीन्द्रिय पंचवृत्तिषु या काचन वृत्तिः शश्वत्तया स्फुरति तदैव ता अमो निखिलापि शीघ्रं सामरस्यमधिरूह्य स्फुरद्वृत्तिसारूप्यं प्राप्य भान्ति पंचसु वृत्तिषु
यत्किमपि तत्र वृत्तेः सिद्धान्ततस्तु वृत्तीनां स्वतः वृत्तेः अवच्छेदकत्वं न भवति। वृत्तीनाम् अवच्छेदकत्वात् वृत्तीनां स्वतः अवच्छेदकत्वात् वृत्तीनाम् अवच्छेद्यत्वं न भवति। वृत्तीनाम् अवच्छेदकत्वं न भवति। वृत्तीनाम् अवच्छेदकत्वं भवति। वृत्तीनाम् अवच्छेद्यत्वं न भवति। तो किन्तु अत्र यतोहि वृत्ति इति पदेन पंचसु स्फुरति देवी वृत्तिषु अत्र प्रमाण विकल्प विपर्यय निद्रा स्मृति इति वृत्तीनां ग्रहणं न कृतं, किन्तु शब्दस्पर्शरूपरसगन्धादीनां ग्रहणं कृतम्। अतएव अत्र आसु शब्दस्पर्शरूपरसगन्धाति षष्वदासु संविदरूपेण शब्दस्पर्शादयो वेद्या वैचित्यात् जागरे पृथक् संविद ऐक्यरूप्यात् न भिद्यते। संविद शक्ति ऐक्यरूप्यात् शब्दस्पर्शरूपरसगन्धादिषु अनुगतापि सा न भिद्यते। अतएव किं पंच षष्वदासु निखिलास्तदैव ताः अतएव अस्य अस्य विचारः श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धि हेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततम पंचकृत्य विदायिने चिदानंद घन स्वात्मा परमार्थावासिनी प्रणम्यन्ते स्वामी शरण Solamente soy parte, no la द्विवेदीमावाः सन्ति किम्? द्विवेदीजी इदानीं क्व सन्ति? देहल्यां चित्रकूटे वा? द्विवेदी महावादा तेषां कुत्र कथासु इदानीं वर्तते तत्रैव वर्तते। ये अस्य पञ्चाङ्गं मम वाट्सएप मध्ये प्रेष्यताम्। जी जी स्वामी जी। जी स्वामी पञ्चाङ्गं मम प्रेषितं वाट्सएप मध्ये। हाँ स्वामी पद मैं एक खाता तत्तीर्ति परक शोधनाय अच्छा। निर्दिष्टः स इदानीमेव प्रेषयति भवन्तं प्रेषयामि अहम् अहं स्वामी इदम् उज्जैन्याम् एका कार्यशाला अस्ति तत्र भवामि। शोभनं हाँ तो इदानीमेव 8 वादनानन्तरम् अहं प्रेषयिष्यामि स्वामी पद। शोभनम्। अच्छा नारायण। हाँ जी स्वामी पद जी प्रणम्यते उसी चरण प्रणाम स्वामी पद जी उसी बार मैं तो आराम स्वादी